वैखानससिद्धे यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे गङ्गां श्रीं पुरुषाणहम् अश्वपूर्वामृतं धियामस्यारतरोदिनीं श्रियं देवीमो श्रीमादेवी द्विषदां तां सोऽस्मितां हिरण्यप्राकाराम् आरुदां दुर्गान्तद्वयं पद्मे स्थितां पद्मवर्णां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियलोके देवजुष्टां दारां तां पद्मिनीमीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मयिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलाञ्चेष।